एकमन्यं श्लोकं व्याख्यान सहितं पठितुम् इष्टवन्तः तथैव कुर्मः पुनरेकवारं दर्शयामि वस्तुतः एक मल्लिनाथस्य अवगमनप्रकारः भवद्भिः अवगम्यते यदि मल्लिनाथस्य अवगमनं करिष्यन्ति तर्हि बहवो लाभाः भवन्ति नाम ततः परं स्वयमपि अध्येतुं बहु समर्थाः भविष्यन्ति अतः पुनरेकवारम् अद्य यद्यपि कश्चन समयावकाशः अपेक्षते तथापि अद्य किञ्चित् एकं श्लोकं वयं पुनः व्याख्यानमुखेन पठिष्यामः श्यामास्वङ्गं चकितहरिणी प्रेक्षणे दृष्टिपातं वक्त्रच्छायां शशिनिशिखिनां वर्धभारेषु केशाम् उत्पश्यामि प्रतनुषु नदीवीथिषु भ्रूविलासान् हन्तैकस्मिन् क्वचिदपि न ते चण्डिसादृश्यमस्ति मम पुस्तके 1.4 तत्र मल्लिनाथस्य व्याख्याने श्लोकतः प्राक् अवतरणिका व्याख्यानमपि भवति अवतरणिका नाम श्लोकस्य पूर्वमेव किञ्चित् भूमिकारूपेणापि क्वचित् व्याख्यातारः लिखन्ति सः व्याख्याभागः अवतरणिका इत्युच्यते अनन्तरं श्लोकस्य अनन्तरं तु प्रतिपदार्थरूपेण व्याख्यानं कुर्वन्ति अस्य श्लोकस्य अवतरणिकां किञ्चित् दीर्घामेव लिखितवान् अस्ति मल्लिनाथः पठिष्यामः सादृश्य प्रतिकृति स्वप्नदर्शन तदंग स्पृष्ट स्पर्शाख्यानि चत्वारि विरहिणां विनोदस्थानानि ये विरही जनाः भवन्ति ते विरहं विनोदयितुम् अपनेतुं प्रायः 4 अभिनिविष्टाः भवन्ति 4 साधनानि ते स्वीकुर्वन्ति तत्र किं सादृश्य दर्शनं प्रियायाः सादृश्य दर्शनम् इति सदृशवस्तु दर्शनेन विनोदनं कुर्वन्ति विरहस्य सदृशवस्तुषु प्रियां दृष्ट्वा विनोदनं कुर्वन्ति विरहस्य विनोदनं कुर्वन्ति इति एकः प्रकारः केचन द्वितीयः उपायः प्रतिकृतिनिर्माणं नाम प्रियायाः चित्राणि विरचय्य स्वयं लिखन्ति तेलुगु मध्ये मल्लीश्वरी इति एक सिनेमा वर्तते तत् विरह विनोद प्रकारः स्वप्नदर्शनं स्वप्ने दर्शनं स्वप्नदर्शनम् इति तत्तु एकः स्वयं कर्तुं न प्रभवति तत् सहजसिद्धतया भवेद्वा न भवेत् परतन्त्रतया एव तद्भवति तदङ्गस्पृष्टस्पर्शनं नाम प्रियया स्पृष्टानि यानि वस्तूनि उपभुक्तानि यानि वस्तूनि शाकुन्तले प्रियोपभुक्त शयनं दृश्यन्तः तृतीयाङ्के वर्तते अतः प्रियया उपभुक्तानां वस्तूनां स्थापनं तेषां स्पर्शनं तेषां दर्शनं तेन सह विनोदकरणमिति विरहिणां विनोदस्थानानि 4 सन्ति अङ्गलेयदर्शनमपि तदेव प्रिया स्पृष्ट विनोदस्थानं नाम एन्जॉयमेंट स्थानम् इति न विनोदशब्दस्य सोऽपि अर्थो वर्तते अत्र विरह अपनयन प्रकारः तथा चोक्तं गुणपताकायां पश्यन्तु कुतः मल्लिनाथः सप्लै करोति इन्फर्मेशन् एन्सैक्लोपीडिया वर्तते शतशः अद्य मल्लिनाथेन उट्टङ्कितानि पुस्तकानि शतशः अद्य नोपलभ्यन्ते गुणपताका इति मया कदापि पुस्तकं तु न दृष्टं वियोगावस्थासु प्रियजन सदृक्षानुभवनं ततश्चित्रं कर्म स्वपन समये दर्शनमपि तदङ्गस्पृष्टानाम् उपनतवतां दर्शनमपि प्रतीकारः
अनंग व्यथित मनसां कोपि गलितः अनंग व्यथित मनसां अनंगेन मन्मथेन व्यथितं येषां मनः तेषां विनोद प्रकाराः इमे चत्वारो भवन्ति इति गुणपताका इति शास्त्रग्रन्थः नाम अहम् उक्तवान् खलु ह्यः सर्वेषु विषयेषु ग्रन्थाः लिखिताः सन्ति भवन्तः जानन्ति पाकशास्त्रं वर्तते संस्कृते नलभीमपाकः इति पाकशास्त्रं तु प्रसिद्धमेव डैटिक्स् वर्तते संगीतशास्त्रं नृत्यशास्त्रं सामुद्रिकशास्त्रम् एवं विरहविनोद नाम बहु जीवनस्य अपेक्षितः सर्व विषयेषु ग्रन्थाः वर्तन्ते अस्तु इदानीं तत् श्लोकं वयं सारार्थः मणिनाथेन कथितः एव चत्वारः उपायाः सन्ति किमर्थम् इत्युक्ते आगामि चतुर्षु श्लोकेषु एकैक उपायस्य उपवर्णनं करोति कालिदासः अत एव माघे मेघे गतं वयः इति कथयति नाम क्रमेण चत्वारः यदा श्लोकाः भवन्ति तेषां शास्त्रीयतां स्थापयितुं व्याख्यातुः कार्यं वर्तते जनाः कथयन्ति व्याख्याता वेत्ति नो कविः कविः अपि यमर्थं न वेत्ति तम् अर्थं व्याख्याता वेत्ति वस्तुतः व्याख्यातॄणां कारणेनैव वयम् अधिकं कवेः हृदयम् अवगन्तुं प्रभवामः उत्तमं व्याख्याता ओहो मया रिकार्डिंग न कृतं करिष्यामः अतः आगामि चतुर्षु श्लोकेषु चतुर्विध विरह विनोदनोपायान् अभिवर्णयति कालिदासः अतः शास्त्रसिद्धं तमर्थं शास्त्रग्रन्थेभ्यः अन्विष्य व्याख्याता सप्लै करोति अवतरणिकाय अवगतवन्तः खलु अनन्तरं पश्यामः तत्र सदृशवस्तुदर्शनमाह प्रथमं किं सदृशवस्तुदर्शनं नाम समानवस्तुदर्शनम् अत्यंत सुंदर श्लोकः श्यामा स्वंगं चकित हरिणी प्रेक्षणे दृष्टिपातं वक्त्रच्छायां शशिनि शिखिनां बर्हभारेषु केशान् उत्पश्यामि प्रतनुषु नदी वीचिषु भ्रूविलासान् हन्त एकस्थं क्वचिदपि न ते चण्डि सादृश्यमस्ति अवगतं वा प्रायः अवगतं साधु तर्हि अधिकं न वक्तव्यं श्यामासु अङ्गं श्यामासु इत्युक्ते अद्य वयं व्याख्यानं न कुर्मः व्याख्यानमेव पठामः श्यामासु प्रियङ्गुलतासु प्रियङ्गुः इति नाम एतादृशस्थलेषु व्याख्यानेन प्रयोजनं नास्ति श्यामशब्दार्थमपि न जानीमः प्रियङ्गुशब्दार्थमपि न जानीमः प्रियङ्गुलता इत्युक्ते श्यामलता श्यामलता इत्युक्ते प्रियङ्गु इत्येव व्याख्यानं कुर्वः कारणं किं लोके तादृशवृक्षसम्पत्तेः संस्कृतशब्देभ्यो वयं दूरं गताः परन्तु जानीमः प्रियङ्गुलता इति लतां वयं जानीमः परन्तु संज्ञा संज्ञि सम्बन्धज्ञानं नास्ति संज्ञिनं जानीमः संज्ञां जानीमः वेंकटेश्वरराव इति नाम जानीमः व्यक्तिविशेषमपि जानीमः परन्तु न जानीमः एष एव वेंकटेश्वरराव इति तदानीं तावत्पर्यन्तं प्रयोजनं नास्ति संज्ञा संज्ञि सम्बन्धज्ञानम् अतः एवमेव लताविशेषः एतादृशस्थलेषु व्याख्यानेषु विशेषशब्दस्य प्रयोगं कुर्वन्ति इत्युक्ते आम्रः इत्युक्ते आम्रः नाम कः इत्युक्ते किं वदामः वृक्षविशेषः आम्रो नाम वृक्षविशेषः प्रियङ्गुः नाम लताविशेषः मन्दारं नाम पुष्पविशेषः ये काइंड ऑफ फ्लावर इति कथयितुं विशेषशब्दस्य प्रयोगः करणीयः अल्टिमेट्ली यावत्पर्यन्तं मन्दारं न दर्शयामि हस्ते गृहीत्वा तावत्पर्यन्तं कथमहं व्याख्यानं करोमि नो पॉसिबिलिटी ए काइंड ऑफ फ्लावर इति आंग्लभाषायां वदन्ति खलु तद्वत् ए काइंड ऑफ इति वक्तुं संस्कृते विशेषशब्दस्य प्रयोगः करणीयः प्रदेशविशेषः कश्चित् न जानाति गुयाना इति फ्रेंच गुयाना इत्युक्ते किमिति प्रदेशविशेषः एवं प्रदेशविशेषः अटलांटा को न जानाति कश्चित् प्रदेशविशेषः राज्यविशेषः व्यक्तिविशेषः
एवं कथयति। तद्वत् श्यामासु प्रियङ्गुलतासु श्यामा सपदि कोशम् उदाहरन्ति एते। श्यामा तु महिलाह्वया लता गोविन्दनी गुन्द्रा प्रियङ्गुः फलिनी फली इत्यमरः। अमरकोशे एतावन्तः शब्दाः सन्ति प्रियङ्गुलतायाः। कश्चित् जानाति का सा लता इति? अतीव सुकुमारवती अतीव वक्राकारतया बहु सुन्दरलता इति। अत एव खलु उपमानं ददाति। यक्षिण्याः उपमानभूता तु योग्या खलु भवेत्। अतः लता स्वपि विशिष्टा काचित् लता या बहु सुन्दरा लता, बहु सुन्दरी लता वर्तते। श्यामासु अंगम शरीरम उत्पश्यामि। श्यामासु अंगम पश्यामि। कथं किमर्थं श्यामलतायाम् अंगं किमर्थं पश्यति इत्युक्ते सौकुमार्यादि साम्यात् अंगं तर्कयामि इत्यर्थः। भवत्याः शरीरे यत् सौकुमार्यं वर्तते तत् समानं सौकुमार्यं तस्यामेव लतायां वर्तते। शाकुन्तले प्रियङ्गुलतायाः उल्लेखो वर्तते। नवमालिका एव वा? नवमालिका इत्यपि एका लता तत्र उट्टङ्किता वर्तते। या काचित् भवतु लतास्वपि काश्चन लताः कठिना भवन्ति स्पर्शे, एषा लता अत्यन्त सुकुमारवती इति तु अवगन्तव्यम्। तथा चकितहरिणी प्रेक्षणे दृष्टिपातम्। चकिताः याः हरिण्यः स्त्रीहरिणाः, स्त्रीहरिणानां स्वभावतः भयः प्राप्तः, तत्र चकिताः अपि सन्ति। इत्युक्ते अत्यन्त चञ्चल नेत्रवन्त्यो भवन्ति, तर्हि नेत्रवत्यो भवन्ति। तर्हि चकितहरिणी प्रेक्षणे चकितानां हरिणीनां नेत्रयोः नेत्रेषु दृष्टिपातं भवत्याः दृष्टिविशेषान् पश्यामि। अंगस्य सादृश्यवस्तु वर्तते प्रियङ्गुलता, वीक्षणानां साम्यं वर्तते चकितहरिणेषु, तर्कया दृष्टिपातं। तथा चकितहरिणीना पश्यतु, चकितहरिणीनां प्रेक्षणे इति, चकितहरिणीनां प्रेक्षणे इति षष्ठीं दर्शितवान् खलु। अद्य व्याख्यानं पठन्तः स्मः, व्याख्यानस्यैव पाठः। तत्र कोऽर्थः? षष्ठी तत्पुरुषसमासः वक्तव्यः इत्यर्थः। परन्तु कर्मधारयं न दर्शितवान्। ततः पूर्वं कर्मधारयो वर्तते। चकिताश्च ताः हरिण्यश्च चकितहरिण्यः इति भवेत्। क्वचित् दर्शयति क्वचित् न दर्शयति, प्रसिद्धत्वात्। अतः विग्रहं कथं वक्तव्यं? चकिताश्च ताः हरिण्यश्च चकितहरिण्यः चकितहरिणीनां प्रेक्षणे चकितहरिणीनां प्रेक्षणं चकितहरिणी प्रेक्षणं तस्मिन् चकितहरिणी प्रेक्षणे इति वक्तव्यं। नाम विग्रहवाक्यं प्रदर्शयति। ते दृष्टिपातं, भवत्याः दृष्टिपातं तत्र पश्यामि। शशिनि श्यामास्वङ्गं चकितहरिणी प्रेक्षणे दृष्टिपातं वक्त्रच्छायां शशिनि। शशिनि इज इक्वल टू चंद्रे। शशिनि इज इक्वल टू चंद्रे। शशिनि इति सप्तमी एकवचनं। शशि शशिनौ शशिना इति नकारान्त पुंलिङ्ग शब्दः, सप्तम एकवचनान्तः चंद्रे। वक्त्रच्छायां इज इक्वल टू मुखकान्तिं। तथा अवगतवन्तः खलु? तथा शिखिनां शिखा येषाम् अस्ति इति शिखिनः मत्वर्थीयः इन् प्रत्ययः, मत्वर्थकः इन् प्रत्ययः। एवञ्च मयूराः तेषां बर्हिणां बर्हभारेषु शिखिनां इज इक्वल टू बर्हिणां कामा एडिशन करणीयं चेत् शिखिनां इज इक्वल टू बर्हिणां कामा बर्हभारेषु इज इक्वल टू बर्ह समूहेषु कामा केशान् पश्यामि। भवत्याः केशपाशं मयूराणां पिच्छेषु अनुभवितुं शक्नोमि। प्रतनुषु स्वल्पासु नदीनां वीचिषु। तनुः ह्यः अपि श्लोके आगतं।
क्षीण क्षीण कृश प्रतनु तरुणा तन्वीष्यामः बुभुक्षायाः तनुभव संकल्पे संकल्पे संकल्पेन प्रविशामि इत्यत्र आरम्भे प्रतनु तरुणा इति वर्तते खलु तनुशब्दो नाम सूक्ष्मम् इत्यर्थः प्रतनुषु अल्पासु नदीवीचिषु नदीनां तरङ्गेषु किमर्थम् अल्पत्वम् उट्टङ्कितं वर्तते इत्युक्ते अधिकवायुः वर्तते चेत् वीचयः महावीचयो भवन्ति बृहदाकाराः वीचयो भवन्ति बृहदाकाराः वीचयो भवन्ति चेत् नारीणां भ्रूलता साम्यं तत्र अनुभवितुं न शक्नुमः नारीणां भ्रूलताः सम्यक् तनीयांसो भवन्ति लघ्व्यो भवन्ति सूक्ष्माकाराः भवन्ति अतः यदा शान्तः वायुर्भवति लघु लघु तरङ्गाः यदा तटाकेषु उत्पद्यन्ते ते च यदा मन्दं मन्दं इतस्ततः चलन्ति तेषु भवत्याः भ्रूविलासानहं द्रष्टुं शक्नोमि इति वदति वस्तुतः संस्कृतसाहित्यं भारतीय संस्कृतसाहित्य अनन्तरमेव भारतीयसाहित्यं संस्कृतसाहित्यम् इत्युक्ते भारतीय इति न वक्तव्यं यतोहि भारतीयं समग्रं साहित्यं संस्कृतसाहित्यस्य ऋणं वहति कार्बन कापी खलु तस्मात् संस्कृतसाहित्ये एव सादृश्य दृष्टिः इति अस्माकम् एकं वैशिष्ट्यं वर्तते पश्यन्तु भवत्सु बहवः आङ्ग्लादि वाङ्मयमपि अधीतवन्तः भवितुम् अर्हन्ति अहमपि ईषत् प्रमाणेन अधीतवान् अस्मि कुत्रापि विश्वस्मिन् विद्यमान सर्ववस्तूनां साम्यम् एव एक वर्णनीयांश रूपेण उपयोगः अन्यत्र भाषासु न कृतः वर्तते यूरोपीय भाषासु नास्ति यथा वयं सिंहः इति एकः जन्तुः तस्य मध्यं नायिकया मध्येन सह वयं सादृश्यदृष्टिः सर्वत्र गजस्य च नायिकाया सम्बन्धम् अस्माकं बुद्धवपि नावतरति परन्तु कवीनां बुद्धौ अवतरति गजस्य यत् गमनं वर्तते तद् गमनम् अत्यन्तं सुन्दरं वर्तते सौन्दर्यदृष्टिः प्रत्येकमपि पदार्थे प्रपञ्चे संसारे लघुपदार्थो भवतु इदानीं नद्यां वीचयः तत्र सादृश्यदृष्टिः सौन्दर्यदृष्टिः तत्र सादृश्येन अन्यत्र तस्य उपवर्णनम् इति यः असौ वर्णनप्रकारः भारतीयानामेव मुद्रा वर्तते असौ प्रकारः कुत्रापि मम यावत् ज्ञानमस्ति अन्यत्र वाङ्मयेषु साहित्येषु एतादृशवर्णनानि एकं द्वयं भवितुमर्हति चन्द्रेण कति पदार्थाः सदृशतया स्वीकृताः संसारे प्रपञ्चे नास्ति तादृशः कोऽपि पदार्थः यस्य सादृश्यं नोपवर्णितं कविभिः संस्कृतकविभिः अवगतं खलु दिस् इस् वन् पेक्यूलियर् अस्माकम् अत्यन्त विशिष्टम् एक नाम असौ वर्णनप्रकारः एतादृशं वैशिष्ट्यं साहित्यान्तरेषु नैव उपलभ्यते भारतीयानामेव इदं वैशिष्ट्यं वर्तते अवगतं खलु कदाचित् पुनः व्याख्यानान्तरे पश्यामः पश्यन्तु कुत्र कुत्र किं पश्यति नदीनां वीचिषु अत्र वीचीनां विशेषणोपादाने न अनुक्तगुणग्रहो दोषः कदाचित् व्याख्यातारः किञ्चित् व्याख्यानान्तराणामपि उल्लेखं कुर्वन्ति कदाचित् भवताम् अनपेक्षितं चेत् परित्यजामि तत्र वदति अनुक्तगुणग्रहः इति दोषो वर्तते अनुक्तः यः गुणः तस्य ग्रहः नाम ग्रहणम् अनुक्तगुणस्य ग्रहणं काव्ये बहवो दोषाः सन्ति तदपि एकं वैशिष्ट्यं मम्मटकाव्यप्रकाशे एक समग्रप्रकरणं काव्यदोषाणाम् उपरि वर्तते एतावत् दूरपर्यन्तं दोषाणां विषये कोऽपि अन्यत्र चिन्तनमेव न अकरोत् एका कथा वर्तते श्रीहर्षः हर्षनैषधं लिख्य मम्मटः तस्य मामा मातुः सोदरः मामा
मातुलः मम्मटः मातुलः हर्षः भागिनेयः इति कथां कथयति सत्यं न हर्षनिषदं लिखित्वा सः तत्र नीत्वा दर्शितवान् मम्मटः उक्तवान् इति अरे रे अहम् इदानीमेव अष्टमं प्रकरणं समापितवान् काव्यप्रकाशे किञ्चित् अग्रे आगन्तव्यमासीत् भवता इत्युक्तवान् इति काव्यप्रकाशे अष्टमं प्रकरणं वर्तते दोषप्रकरणं किञ्चित् अग्रे भवान् आनीतवान् चेत् सर्वाणि उदाहरणानि अत्रैव ददामि स्म अन्विष्य अहम् उदाहरणानि दत्तवान् अस्मि किञ्चित् अग्रे आगन्तव्यमासीत् इति मम्मटः उक्तवान् इति कथां श्रावयति इत्युक्ते श्रीहर्षनैषधे तावन्तो दोषाः सन्ति इति विदुषाम् अभिप्रायः परन्तु हर्षनैषधम् अतीव गम्भीरम् बहु बुद्धिः सर्वशास्त्राणाम् अध्ययनानन्तरम् अध्ययनं काव्यं तद्भवति नो चेत् एका पङ्क्तिरपि नावगम्यते शास्त्रार्थान् सर्वान् पिण्डीकृत्य आनीय स्थापितवान् नैषधे अत एव बहु उत्तमं श्रीहर्षनैषधं वर्तते तत्र अन्यापि काचित् कथा वर्तते भवन्तो जानन्ति तस्य मेधाशक्तिं नाशयितुं प्रतिदिनं माशासनमेव तेभ्यः दत्तमिति 9th ड्राफ्ट् इति नववारं लिखितं हर्षनिषदमेव वयम् इदानीं पश्यामः इति प्रथमवारं यत् लिखितं तत् केनापि नावगतं ततः शिथिलीकृत्य नववारं शिथिलीकृत्य लिखितं यद् हर्षनिषदं तद् इदानीं वयं पठितुं कष्टम् अनुभवामः इति कथयन्ति नववार लेखनसमये प्रतिदिनं तस्य मासाहारः माषः बुद्धेः मान्द्यं जनयति इति लोकाः कथयन्ति तत्र काचित् कथा वर्तते तस्मिन् अवसरे किं करोति इति कश्चित् उक्तं पृष्टवान् इति नैषधकारः हर्षं सः उक्तवान् अशेष सेमुषी मूष माषमश्नामि इत्युक्तवान् इति अशेष सेमुषी मूष माषमश्नामि इति तथापि कवितां करोति सः इत्यादि चमत्काराः संस्कृतवाङ्मये बहवः वर्तन्ते अत्र वस्तुतः स दोषो नास्ति इति कथयति भ्रूविलासान् भ्रूपताकाः इति पाठे ध्रुवः पताकाः इव इति उपमितसमासः ध्रुवः पताकाः इव इति उपमितसमासः क्वचित् मलिनाथसमये भ्रूपताकान् इति पाठः तेन प्राप्तो वर्तते पताका नाम मंदिरेषु उपरिष्टात् फ्लैग्स तत्रापि विलासः भवति खलु कंपनं भवति खलु भ्रूलता कंपनेन सादृश्यम् अनुभवति सादृश्य दृष्टिः इति भारतीयानाम् एकं सुमहत् वैशिष्ट्यम् उत्पश्यामि इति सर्वत्र संवर्ध्यते वस्तुतः मल्लिनाथः किं कथयति यद्यपि अनुक्तगुणग्रह इति दोषस्य प्रसंगो वर्तते परन्तु यदि प्रतनुषु इति विशेषण अभावे वीचीनां महत्त्वं यदि भवेत् तर्हि भ्रुवां साम्यं तत् न सिद्ध्यति तत्र न सिद्ध्यति इति कारणात् भ्रूसाम्य सिद्ध्यर्थं प्रतनु इति विशेषणं सार्थकमेव इति कथयति उत्पश्यामि इति सम्बध्यते तथापि नास्ति मनो निर्वृतिः इत्याशयनाः हन्ति तर्हि सर्वत्र स्वनायिकायाः साम्यं सर्वत्र सर्वदा पश्यति चेत् तेन सन्तुष्टव्यम् इत्युक्ते तथापि निर्वृतिः नास्ति आनन्दो नास्ति इति अनन्तरं वदति हन्ता इत्युक्ते विषादे इत्यर्थः हन्ता इस् इक्वल् टु विषादे न हन्ता इति शब्दः विषादार्थे प्रयुज्यते तत्र कोशं दर्शयति हन्त हर्षेऽनुकम्पायां वाक्यारम्भ विषादयो इत्यमरः वाक्यारम्भेऽपि हन्ता इति प्रयोगं कुर्वन्ति हन्तते कथयिष्यामि अपि च तत्र गीतायां परन्तु शाकुन्तलेऽपि बहुवारं हन्ता वाक्यारम्भे एक इट इज ए वे ऑफ स्टार्टिंग ए सेंटेंस तत्र अर्थो नास्ति वाक्यारम्भः इत्यर्थः हन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः हर्षे अनुकंपायां वाक्यारम्भे विषादे च अमरः हन्तशब्दः प्रयुज्यते हे चन्वी कोपने इत्यर्थः
चण्डी इत्युक्ते कोपना कोपना नाम कोपशीला कोपना नाम अत्र ताच्छील्यार्थः प्रत्ययः एषः कोपः शीलं यस्याः सा कोपना नाम सर्वदा कोपमेव करोति तथा भवन्ति काश्चन किं कुर्मः चण्डस्तु अत्यन्तकोपनः इत्यमरः गौरादित्वा नीष् कथं नीष् आगतम् इत्युक्ते गौरादिगणात् तत् व्याकरणम् उपमान तत्र उपमानकथनमात्रेण न कोपितव्यम् इति भावः इदानीं यक्षः सन्देशं प्रेषयति मेघमुखेन प्रियायै सन्देशं प्रेषयति अहं भवत्याः सादृश्यं तत्र पश्यामि अत्र पश्यामि अत्र पश्यामि इत्युक्ते एषा कुपिता भवेत् खलु मम सादृश्यं सर्वत्र पश्यति मां तु न पश्यति इति कोपः आगच्छति खलु एवं कोपः न करणीयः इति चण्डी इति तत्र सम्बोधनं कृत्वा तां प्रसादयति हन्ता तथापि मम सन्तोषस्तु नास्ति कुतः एकस्थं त्वदीयं सादृश्यं न पश्यामि हन्तैकस्थं क्वचिदपि न ते चण्डी सादृश्यमस्ति सादृश्यं भवत् अंशतः तत्तत् पदार्थेषु अनुभवामि परन्तु भवत्याः समग्र सादृश्यं एकदेशस्थितं द्रष्टुं तु न शक्नोमि इति अहं खिन्नो भवामि इति कथनेन सा तुष्टा भवेत् नो चेत् ओ एष सर्वत्र एवमेव मां विस्मृत्य मनः विनोदयति इति रूपेण कोपं न कुर्याः अहं कष्टमेव अनुभवन्नस्मि इति कथयितुं हन्तैकस्थं लिखति पश्यतु उपमानकथनमात्रेण न कोपितव्यम् इति भावः कदा कदाचित् स्त्रीणां कृते किमपि वदामः ते कुपिता भवन्ति एतादृशी शाटिका परस्मिन् दिने अन्यत्र काचित् महिला धृतवती तदपि अत्यन्तं योग्यमस्ति इत्युक्ते मम शाटिका योग्या अस्याः प्रोक्ताय शाटिका सुन्दरा वर्तते इति वक्तुं नायकस्य प्रवृत्तिः परन्तु सा अन्यथैव स्वीकृत्य अन्याः धरन्ति चेत् योग्यानि भवन्ति इत्यादि आरभन्ते तर्हि पुनः प्रसादः करणीयः संसारः वर्तते उपमानकथनमात्रेण न कोपितव्यम् इति भावः क्वचिदपि कस्मिन्नपि एकस्मिन् वस्तुनि ते तव सादृश्यं नास्ति एकस्मिन् वस्तुनि भवत्याः सादृश्यं दुर्लभं नाम भवती अनन्वयालङ्कारः व्यङ्ग्यमर्यादया अनन्वयालङ्कारः भवती भवती एव भवत्याः सादृश्यं क्वचिदपि अन्यत्र द्रष्टुं इदानीं सा सुस्था नो चेत् न केवलं नायकं ताडयिष्यति मेघमपि ताडयिष्यति अतः न निर्वृणोमि इत्यर्थः अनेन अस्याः सौन्दर्यम् अनुपमम् इति व्यज्यते यक्षिण्याः सौन्दर्यम् अनुपमम् उपमानरहितम् अनन्वयालङ्कारः ध्वनिना बहु सुन्दरः श्लोकः एकवारं कृपया पुनः पठिष्यामः श्यामास्वङ्गं चकितहरिणी प्रेक्षणे दृष्टिपातम् वक्त्रच्छायां शशिनिशिखिनां बर्हभारेषु केशान् पुत्पश्यामि प्रतनुषु नदीवीचिषु भ्रूविलासान् हन्तैकस्थं क्वचिदपि न ते चण्डीसादृश्यमस्ति महोदय चण्डी इत्युक्ते देवी दुर्गा अपि अस्ति दुर्गा अपि कोपना खलु चण्डी इत्युक्ते कोपवती इत्यर्थः दुर्गा माता अपि कोपवती कोपना वर्तते तत्र शब्दप्रयोगाः द्वेधा भवन्ति रूढ्या तत्र चण्डी नाम तत्र मातुः नाम रूढी अत्र रूढ्यर्थे न प्रयोगः अत्र योगार्थे प्रयोगः नाम कोपना इत्यर्थः किमर्थं कोपः इत्युक्ते भवदीय सादृश्यम् अन्यत्रापि वर्तते इति कथनेन सा कदाचित् कुपिता भवेत् यतोहि स्वभावसिद्धं सर्वदा स्त्रीणां सकाशे इदमेव वक्तव्यं भवती एव सुन्दरी वर्तते अन्या या कापि एवं नास्ति तदानीमेव तुष्टा भवति तर्हि भवन्तु
तथैव करिष्यामि। संबोधना विभक्ति महोदय। चण्डी बर्हभारेषु बर्हो नाम मयूरस्य पिच्छं तेषु बर्हभारः मयूरस्य विशालं बर्हः वर्तते। बर्हो नाम दट् टेल् आफ् ए मयूर। तत्र केशस्य साम्यं पश्यामि, केशपाशस्य साम्यं तत्र पश्यामि इति कथयति। एकैकस्मिन् जागतिकपदार्थे ये जगति विद्यमानेषु एकैकस्मिन् पदार्थे भवत्याः सौन्दर्यस्य एकैकम् अंशम् अहं पश्यामि, परन्तु समग्रतया भवत्याः औपम्यं कुत्रापि प्रपञ्चे न पश्यामि, तेन खिन्नो भवामि इति स्वकीयं मनसः लेशं प्रतिपादयामि। अवगतं खलु? इतः परमपि एषोऽपि श्लोकः महान् वर्तते। त्वामालिख्य प्रणयकुपितां धातुरागैः शिलायाम् आत्मानं ते चरणपतितं यावदिच्छामि कर्तुम् आश्रयैस्तावन्मुहुर्भजितैर्दृष्टिरारुप्यते मे क्रूरस्तस्मिन्नपि न सहते संगमं नौ कृतान्तः। बहु उत्तम श्लोकः। त्वाम् आलिख्य प्रणयकुपितां धातुरागैः शिलायां। प्रथम श्लोके सादृश्य दर्शनम् एकः विनोदोपायः सः वर्णितः। द्वितीयः विनोदोपायः कः? प्रतिकृति निर्माणं द्वितीयः विनोदोपायः। अतः प्रतिकृति निर्माणस्य उल्लेखं करोति। त्वाम् आलिख्य प्रणयकुपितां धातुरागैः शिलायाम् आत्मानं ते चरणपतितं यावत् इच्छामि कर्तुम् आश्रयैः तावत् मुहुः उपचितैः दृष्टिः आलुप्यते मे क्रूरः तस्मिन् अपि न सहते संगमं नौ कृतान्तः। तत्र किं वदति? त्वाम् आलिख्य प्रणयकुपितां धातुरागैः शिलायाम्। इदानीं सः रामगिर्याश्रमे वर्तते। तस्य कृते तत् आर्टिस्ट् स्टूडियो मध्ये यानि उपकरणानि सन्ति तानि सर्वाणि न सन्ति। ड्राइंग बोर्ड, ड्राइंग स्टैंड इत्यादिकं सर्वं नास्ति। अतः एकस्यां शिलायां विशालायां शिलायां धातुरागैः पेंट कर्तुं वर्णाः न सन्ति। स तु क्वचित् अरण्ये वर्तते, चित्रकूटे। धातवः भवन्ति खलु अरण्ये, गैरिकादि धातवो भवन्ति। विविधवर्णयुक्ताः मृत्तिकाः पुष्पपरागाः इत्यादयो भवन्ति। गैरिकादि धातवः इति कथयन्ति। गैरिकधातुः रक्तवर्णो भवति, अन्यः कश्चन पीतवर्णो भवति। एवम् अरण्येषु प्राप्यन्ते। तैः तान् धातुरागान् परितः उपलभ्यमानान् संगृह्य मनोविनोदनार्थम् एकस्यां शिलायां भवत्याः चित्रणमहं धातुरागाणां तत् धातुभिः भवत्याः चित्रम् अहं तत्र पोज किमस्ति, कीदृश पोज स्वीकृतवान्? शाकुन्तले अन्यदेकं वर्तते। शाकुन्तले अन्यदेकमस्ति। षष्ठाङ्के मधुकर वृत्तान्तस्य चित्रणं करोति दुष्यन्तः। शाकुन्तलमधीतं खलु? हाँ, षष्ठाङ्के मधुकरेण भीता या प्रथमं शकुन्तला तथैव खलु तेन दृष्टा। प्रथमदर्शनं शकुन्तलायाः मधुकरेण पीडिता भीता चेव खलु दुष्यन्तेन दृष्टा। तदेव चित्रयति षष्ठाङ्के मनोविनोदार्थम्। अत्र प्रणयकुपिता, प्रणयार्थं कुपिता इत्युक्ते स्त्रीणां विशेष सौन्दर्यम् अधिकतरम् अधिकतमं भवति यदा ईषत्ताः कुपिताः भवन्ति। ईषत् कुपिताः भवन्ति चेत् तेषां मुखसौन्दर्यं वर्धते। परन्तु स कोपः महान् न भवेत्। महान् भवति चेत् काठिन्यमस्ति। अपि च प्रणयार्थं यदा कुपिताः भवन्ति तदानीम् इतोपि वैशिष्ट्यं वर्तते। कोपस्य हेतु सती कुपिता यदा भवन्ति तदानीमपि किञ्चित् सौन्दर्यं वर्धते। परन्तु वस्तुतः कोपस्य हेतोः
अभावे प्रणयार्थमपि ते कुपिताः भवन्ति। नायकं वशीकर्तुं विविध उपायाः भवन्ति, तत्र एषोऽपि कश्चन तेषाम् उपायः। अतः तादृशस्थितौ तेषां सौन्दर्यम् अधिकतरमिति कवयः वर्णयन्ति, अहं न जानामि। एतत् सर्वं मम शिरसि किमपि न करणीयं, कवयः वर्णयन्ति। अतः या सा प्रणयकुपिता नायिका आसीत्, सा मुद्रा तस्य हृदये बहुकालं यावत् निविष्टा वर्तते। प्रत्येकं नायकस्य स्वनायिकायाः काश्चन मुद्राः स्थिराः भवन्ति हृदये। अस्य हृदये प्रणयकुपितायाः यक्षिण्याः मुद्रा स्थिरा वर्तते। तामेव मुद्रां एषः धातुरागैः शिरायां लिखितवान्। शिरायां धातुरागैः प्रणयकुपितां त्वामालिख्य, प्रणयार्थं कुपितां प्रणयकुपितां, स्नेहेन कुपितां, कोपः वास्तवो न, स्नेहेन कुपिता कोपः यः वर्तते तादृशीं त्वामालिख्य। यदा नायिका कुपिता भवति तर्हि नायकेन किं करणीयं? तदपि अवगन्तव्यं वर्तते, विशेषेण अवगन्तव्यं वर्तते। तत्रापि पञ्चषड् अवस्थाः चिन्तिताः तत्र वर्तते। अलङ्कारशास्त्रे तत्रापि सप्तावस्थाः वर्तन्ते। प्रथमं नाना इति वक्तव्यम्, अनन्तरम् इदं वक्तव्यम्, अन्तिमतया पादयोः पतनं पादपतनं सर्वान्तिम उपायः। प्रणयकुपितां नायिकां पुनः वशीकर्तुं पादपतनं विहितं वर्तते। श्रीकृष्ण भगवान् अपि कृतवान्, पादताडनमपि अनुभूतवान्, पतितवान् एव न, पादताडनमपि अनुभूतवान् वर्तते। अत एव खलु लीलाः कृष्णस्य विचित्राः भवन्ति। अतः पादपतनं विहितम्। अतः इदानीम् एषः किमिच्छति स्म, तस्याः चित्रं समया समाप्य स्वकीयं चित्रं पादे पतितमिव आत्मनश्चित्रं कर्तुम् इष्टवान्। आत्मानं ते चरणपतितं, ते तव चरणपतितं, चरणयोः पतितं चरणपतितं, सप्तमी तत्पुरुषसमासः। चरणयोः पतितमिव आत्मानं चित्रयितुं यावदिच्छामि कर्तुम् इष्टवान् तावदेव, कर्तुं न शक्तः, परन्तु इष्टवान्। यावदिच्छामि, यावदिच्छामि नाम यावता कालेन इच्छामकरवम् तावता कालेन आश्रयिस्तावन् मुहुरुपचितैः। नेत्रयोः जल बाष्पकणाः अधिकतया मुहुः भूयो भूयः उपचिताः आसन्। उपचयो नाम वृद्धिः, अपचयो नाम ह्रासः। उपचयः अपचयः, अपचयो नाम पृषता, उपचयो नाम वृद्धिः। आश्रयैः मुहुरुपचितैः, मुहुः भूयो भूयः, उपचितैः वृद्धिङ्गतैः, आश्रयैः जलबिन्दुभिः नेत्रबाष्पैः दृष्टिः आलुप्यते मे। मम दृष्टिरेव लुप्यते। यदा वर्णलेखनार्थं दृष्टिरपेक्षिता। दृष्टौ नेत्रयोः निरन्तर जलप्रवाहो भवति चेत् दृष्टिः द्रष्टुं न शक्यते। अतः तस्याः सन्दर्शनमात्रेण पूर्वं एष कदाचित् किमपि अपराधं कृतवान् स्यात्, अतः तत् स्मरणेन सा यदा कुपिता वर्तते तदानीं पादपतनविषये यदा स्मरणमेव जातं, तं पूर्वसम्पन्नं तद्वृत्तान्तं विभाव्यैव मनसि दुःखस्य आधिक्यं जातम्। आधिक्यकारणात् निरन्तरम् अश्रुप्रवाहः नेत्रयोरभवत्। अश्रुप्रवाहकारणात् आत्मनश्चित्रं तत्र लेखितुमेव न शक्तः। ब्लर्ड् विजन् अभवत्। आश्रयैः मुहुः उपचितैः, मुहुः भूयो भूयः उपचितैः वृद्धिङ्गतैः आश्रयैः जलबिन्दु नेत्रबिन्दुभिः दृष्टिः मे मम दृष्टिः दर्शनं वीक्षणम् आलुप्यते, नष्टं भवति। अतः बहुवारं प्रयत्नमकरवम् आत्मनश्चित्रं कर्तुं, बहुवारं विफलो जातः। तत्र अनन्तरं कथयति, क्रूरः विधिः, सः क्रूरः विधिः एतावान् क्रूरो वर्तते, तस्मिन्नपि चित्रे अपि नौ आवयोः संगमं न सहते।
न केवलं भौतिकतया आवयोः संगमं न सहते विधिः इत्येव न, यतोहि अहं मम चित्रमपि पूरयामि चेत्, मदीयं चित्रमपि तत्र पूरयामि चेत् आवयोर्द्वयोः अट्लीस्ट् चित्रे वा संगमः भवितुमर्हति स्म। एतदपि सः क्रूरः विधिः न सहते, अतः मम चित्रम् अहं लेखितुमेव असमर्थो जातः। तर्हि तत्र भवत्याः चित्रं कथं लिखितवान् इत्युक्ते तत्र भवत्याः दर्शने अस्य उत्सुकता वर्तते खलु। किमर्थं बाष्पाणि तदा नागतानि? मनोवैज्ञानिकदृष्ट्या अपि कालिदासम् अवगच्छन्तु। यावत्पर्यन्तं नायिका चित्रनिर्माणम् अकरोत् तावत्पर्यन्तं बाष्पाणि न जातानि। कुतः? नायिका संदर्शन उत्सुकता वर्तते, तेन कारणेन उत्सुकता कारणेन दुःखं न जातम्, इच्छा वर्तते, दिदृक्षा वर्तते, तेन कारणेन तस्याः चित्रं तु पूर्णं जातम्। यदा तस्याः चित्रं पूर्णं जातं, स्वकीय चित्रकरण समये वियोग दुःखस्य आधिक्यं जातम्, अतः स्वकीय चित्रणं कर्तुं न शक्तम्। तर्हि वदति भगवतः भगवान् एतावत् विधिः एतावत् दूरं क्रूरो वर्तते यत् भौतिकतया न भवतु नाम संगमम् आवयोः, परन्तु चित्रेपि आवयोः संगमं न सहते। क्रूरः तस्मिन् अपि शब्दे ध्वन्यालोके आनन्दवर्धनः कथयति, एक वर्णेन अक्षरेण अक्षर एकदेशेनापि व्यञ्जना भवति इति बहु विस्तरेण तृतीयोद्योते अद्भुतं लिखति। ध्वन्यालोकग्रन्थः पठनीयो वर्तते आनन्दवर्धनस्य। तत्र इदमेव वर्तते, अपि इति केवलम् अपि शब्दः अत्र श्लोके नास्ति चेत् श्लोके आत्मा एव नास्ति। केवलम् अपि शब्द कारणेन एतावत् सौन्दर्यं वर्तते। क्रूरस्तस्मिन् अपि, तस्मिन्नपि चित्रे अपि नौ आवयोः संगमं संयोगं क्रूरः कृतान्तः क्रूरः विधिः न सहते, न अनुमन्यते, न tolerates. He doesn't tolerate our union even in the picture, less in physical form. Okay. Tvamadi pranaya kukitam dhaturavai silayam atmanam te charanapatitam yavadichhami kartum asraistavan muhurvajitayir drishtiraaduvyate me क्रूरस्तस्मिन् अपि न सहते संगमन्नौ कृतान्तः। कोऽपि क्लेशः नास्ति खलु? मुहुः इत्युक्ते अधिकं, मुहुः इत्युक्ते अधिकं, मुहुः इत्युक्ते भूयो भूयः अधिकं। कृतान्तः कृतान्तः नाम विधि, कृतान्तः नाम विधि, कृतान्तः विधि, फेट। कृतमन्तं करोति। वस्तुतः इदानीं कक्ष्यायां न भावना दृष्ट्या स्वयं पठन्ति यदा नेत्रयोः जलबिन्दवः विश्वतोमुखमपि दृश्यते। बहु एष श्लोकः बहु रोदयति। क्रूरस्तस्मिन् अपि न सहते संगमन्नौ कृतान्तः इत्यनेन विरहस्य अवस्था उत्कट अवस्थां सः ध्वनयति। You can imagine his pain of separation. But he has compromised not to be in union physically, but even in the film he could not get that benefit of being united with her lover. That's the moving point. श्लोके यद् दृश्यते पुनः वक्तुं न शक्यते। अशक्यते, भावना प्रपञ्चते न भावनात्मकं काव्यं। वस्तुतः माया पूर्वमेव प्रतिज्ञायते, मेघसन्देशः कक्ष्यायां न अध्यापनीयः न अध्येतव्यः। संस्कृतभाषायाम् अधिकारं प्राप्य सम्यक् रूपेण संस्कृतभाषां वशीकृत्य स्वयम् अध्येयो ग्रन्थः। स्वयमेव इदमपि तथैव, कादम्बरी अपि तथैव। कादम्बरी अपि अतीव विलक्षणा वर्तते, बहु सुन्दरं, बहु मूविङ्ग् भवति कादम्बरी, अपि च शाकुन्तलमपि। परन्तु मेघसन्देशे भावनाधिक्यं वर्तते। इदानीं स्वप्नदर्शनं,
तृतीयः विनोदोपायः कः? स्वप्नदर्शनं। मामाकाशप्रणिहितभुजं निर्दयाश्लेषहेतोः लब्धायास्ते कथमपि मया स्वप्नसन्दर्शनेषु पश्यन्तीनां न खलु बहुशो न स्थली देवतानां मुक्ता स्थूलास्तरुकिसलयेष्वश्रुलेशाः पतन्ति। माम् आकाश प्रणिहित भुजं, माम् आकाश प्रणिहित भुजं निर्दयाश्लेष हेतोः लब्धायाः ते कथमपि मया स्वप्न संदर्शनेषु पश्यन्तीनां न खलु बहुशः न स्थली देवतानां मुक्ता स्थूलाः तरुकिसलयेषु अश्रुलेशाः पतन्ति। किं वदति? स्वप्न संदर्शनेषु कथमपि स्वप्न संदर्शनेषु मया लब्धायाः ते। कथमपि कथमपि इत्युक्ते वियोगवतां पुरुषाणां निद्रा सुलभा नास्ति। निद्रायाः अभावे स्वप्नोऽपि सुलभो नास्ति। अतः कथमपि महता क्लेशेन 5-6 दिवसानन्तरं शरीरधर्मरूपेण यदा निद्रा आयाति, निद्रां बहुदूरं व्याक्षेप्तुं न शक्नुमः, भोजनं वा व्याक्षेप्तुं शक्नुमः। निद्रा तु यदा कदाचित् 10 निमेषपर्यन्तम् आत्मानं शरीरं वशीकरोत्येव। 1 नाइट आउट करोति चेत् द्वितीय नाइट आउट कर्तुं न प्रभवति, निद्रायाः स्वभावः। अतः तथा शरीरधर्मरूपेण यदा कदाचित् बहुकालानन्तरं निद्रा आगता चेदपि तस्यां निद्रायां यदा कदाचित् भवत्याः स्वप्नसन्दर्शनं जातं चेदपि इदमपि कष्टम्, इदमपि भूयो भूयः न भवति, बहु कष्टेन भवति। तथा कष्टेन यदा इदं जातं तस्मिन् समये कथमपि महता कष्टेन मया स्वप्नसन्दर्शनेषु लब्धायाः, स्वप्ने सन्दर्शनं यदस्ति तत्र भवती यदा लब्धा वर्तते, कदा कदाचित् भवती स्वप्ने आयाति, तदानीं ते तव तादृश्याः भवत्याः निर्दय आश्लेष हेतोः, दयारहित आश्लेषः नाम गाढाश्लेषः इत्यर्थः। आश्लेषकरणे दया न भवति, तर्हि गाढता न भवति। अतः निर्दय आश्लेष हेतोः गाढालिंगन हेतोः माम् आकाश प्रणिहित भुजम्, एवं भुजद्वयमपि साचीकरोति। कुत्र? सा तु स्वप्ने वर्तते, साक्षात् तु नास्ति खलु। अतः अस्य निद्रावस्थायामेव भुजद्वयम् आकाशं प्रति गतम्। अग्रे दृश्यते खलु नायिका, ताम् आलिङ्गितुं एवं गच्छति। नायिका नास्ति, तथापि हस्तयोः साचीकरणं सम्पन्नं निद्रायामपि। तादृश दुस्थितिं दृष्ट्वा पश्यन्तीनां, तादृश क्लेशकरं सन्निवेशं दृष्ट्वा काः? स्थली देवतानाम्। अत्र काः सन्ति? परितः कोऽपि नास्ति, एकाकी वर्तते अरण्ये। अतः अरण्यदेवताः, स्थलदेवताः याः सन्ति, वनदेवताः भवन्ति खलु, वनेषु वनदेवताः भवन्ति। तासां वनदेवतानां बहुशः भूयो भूयः मुक्ताः मुक्ताः इव स्थूलाः अश्रुलेशाः, अश्रुबिन्दवः तरुकिसलयेषु पतन्ति। यदा माम् एवम् उन्मत्तावस्थायां स्वप्ने लब्धां भवतीम् आलिङ्गितुं शून्याकाशे हस्तप्रसारणं करोमि, इमां मदीयां दीनाम् अवस्थां दृष्ट्वा न केवलम् इतर मनस्विनां मनांसि द्रवीभवन्ति, अपि तु तरुलतादीनामपि मनांसि द्रवीभवन्ति, वनदेवतानामपि मनांसि द्रवीभूत्वा तासां वनदेवतानां नेत्रेभ्यः अश्रुपातः पतति, यत्
तत् किसलयेषु मुक्ताबिन्दुरूपेण परिदृश्यमानं वर्तते इति कथयति। प्रातःकाले तरुकिसलयेषु वृक्षस्य किसलयेषु हिमबिन्दवः भवन्ति खलु, तेषु सहजसिद्धेषु हिमबिन्दुषु वनदेवतानाम् अश्रुबिन्दु आरोपणम् उत्प्रेक्षणं करोति। वनदेवताः किमर्थं रुदन्ति इत्युक्ते मदीयां दीनावस्थां दृष्ट्वा ताः एवं रुदन्ति इति कथयति। तत्र नयिद्वयं वर्तते। नयिद्वयं नाम स्थलीदेवतानां तरुकिसलयेषु, तरूणां किसलयेषु, किसलयः नाम पल्लवः, तरूणां वृक्षाणां किसलयेषु पल्लवेषु अश्रुलेशाः, अश्रूणां मुक्तास्थूलाः, यद्यपि लेशाः तथापि बृहदाकाराः भवन्ति। मुक्ताः इव स्थूलाः, मुक्ताः इव स्थूलाः, उपमितसमासः, मुक्ताः इव स्थूलाः मुक्तास्थूलाः, उपमान पूर्वपद कर्मधारय समासः, उपमितसमासः। मुक्ताः इव स्थूलाः अश्रुलेशाः वृक्षाणां पल्लवेषु पतन्ति, नूनं पतन्ति, न पतन्ति इति न, न पतन्ति इति न इत्युक्ते अवश्यं पतन्ति इत्यर्थः। तत्र विधेः दार्ढ्यं सम्पादयितुं डबल नैव प्रयुज्यते। डबल नेगेटिव मेक्स a stronger positive, a stronger positive. अतः तथा अस्याम् अवस्थायां यं कमपि पश्यामः अस्माकमपि नेत्रयोः अश्रूणि पतन्ति एव। माम् आकाशप्रणिहितभुजम्, आकाशो नाम शून्यं, शून्ये प्रणिहितौ भुजौ यस्य सः शून्यप्रणिहितभुजः तम् आकाशप्रणिहितभुजं, प्रणिहितं नाम साचीकृतं। भवती प्राप्तवती इति चिन्तयित्वा शून्याकाशे यदा अहं बाहुप्रसरणं करोमि तां दीनावस्थां दृष्ट्वा वनदेवताः अपि द्रवीभूताः सत्यः रोदनं कुर्वन्ति। तदानीं ये अश्रुबिन्दवः अपतन् ते एव तरूणां किसलयेषु हिमबिन्दुरूपेण सन्दृश्यन्ते इति कथयति। Sympathetic theory. Sympathetic theory. Sympathetic theory. The entire situation around me, context around me, entire all the objects around me, even though I am all alone, are in compassion with me, seeing my pitiable condition. Iti reporting karoti. Katham vartate adhyayam. Mukta sthula ityuktha. Mukta sthula. Mukta sthula, muktaha iva sthula. Sthula nama big enough. Sthula sukshma. Sthula into sukshma. Sukshma means minute, sthula means opposite, considerably big. Muktaha nama pearls. Pearls iva prayaha ashrubindunam mukta bindubhis saha aupamyam varnayanti kavayah. The great point I told you today, just extend it in your mind. This Indian mind, Indian genius mind was able to see the similarity of worldly objects, and the descriptions based on that is something unique in Indian literature. It's not there in any other literature. I read a little bit of Victorian English and all that. It's not there. It's not. अश्रुधारण समाधि विध्वन्यते पुरुषो। अत्रापि अस्मिन्नपि श्लोके बहु व्याख्यानं किञ्चित् गम्भीरमेव उक्तम्। अत्र किं कथयति, कदाचित् व्याख्यातारः अपेक्षितमर्थम् अनपेक्षितमर्थमपि कथयति। तरुकिसलयेषु बिन्दवः दृश्यन्ते इति वर्णितं खलु। तरूणां पल्लवेषु हिमबिन्दवः दृश्यते। स्वभावसिद्धमिदं। प्रातःकाले वृक्षा पल्लवेषु हिमबिन्दूनां दर्शनं न पश्यामः, तदेव वर्णितमत्र। तत्र मल्लिनाथः कथयति क्षितौ न पतन्ति इति, क्षितौ पतनं न वर्णितम् इति कथयति। कुतः क्षितौ पतनं न कथितम् इत्युक्ते
महात्म गुरुदेवानाम् अश्रुपातः क्षितौ यदि देशभ्रंशो महद्दुःखं मरणं च भवेत् ध्रुवम् इति शास्त्रं वर्तते। देवतानां महात्मनां गुरूणां च अश्रु कदापि भूमौ न पतेत्। पतितं चेत् तस्य देशस्यैव समग्रस्य देशस्य नाशो भवति इति शास्त्रं वर्तते। अतः वनदेवतानाम् अश्रुबिन्दवः तरु किसलयेषु पतिताः, अधः न पतिताः इति वर्णने औचित्यं वर्तते इति व्याख्यातः। कुत्र कुत्र विद्यमानं धर्मशास्त्रं वा आनीय कुत्र सङ्गमयन्ति एते व्याख्यातारः सर्वज्ञाः। मूविङ्ग् एन्सैक्लोपीडियास् ते आसन्। एन्सैक्लोपीडिया अस्माभिः सहस्रं जनानां साहाय्येन लिखित्वा लैब्ररी मध्ये स्थापनीयम् एतेषु दिवसेषु। ते तु चलन्त एव एन्सैक्लोपीडिया भवन्ति स्म। अस्माकं विलक्षणपद्धतिरासीत्, विद्याध्ययनपद्धतिरासीत्। कुत्रापि भाषा अध्ययने निघण्टूनां कण्ठस्थीकरणं श्रुतं वा दृष्टं वा नास्ति खलु। संस्कृते तु आरम्भ एव अमरानिर्जरादेव वर्षद्वयं वर्षत्रयं यावत् रटन् आसम्। किं करोमि इति अहं स्वयमेव न जानामि। गुरुः ताडयति अमरानिर्जरादेव अमरानिर्जरादेव। काण्ड त्रिकाण्डशेषः कण्ठस्थः, शब्दरूपाणि कण्ठस्थानि, धातुरूपाणि कण्ठस्थानि। किमर्थं करोमि न जानामि, परन्तु अद्य कुटुम्बशास्त्री अस्मि तेन इदानीम् अहं तु विस्मृतवान्। एते व्याख्यातारस्तु न विस्मरन्ति। तेषां प्रायः 10-12 निघण्टवः अत्रैव भवन्ति। अत एव तेषां लैब्ररी कुत्र वर्तते, वेब् कुत्र वर्तते सर्च् कर्तुम् अत्रैव उपविश्य लिखन्ति। तेषां बुद्धौ एव वर्तते अमरः। अत एव कदाचित् एवम् उल्लिखिताः अंशाः तत्तद् ग्रन्थेषु नोपलभ्यन्ते। तत्र कारणमपि जनियन् कारणमेव। ते स्वकीय बुद्धिस्मृतौ संस्थाप्य लिखन्तः आसन्। क्वचित् भ्रमप्रमादात् किमपि रिसर्चर्स् तदेव गृह्णन्ति इति एकम्। अथवा तैर्दृष्टपत्र ताळग्रन्थेषु तद् सः श्लोकः भवितुमर्हति। अनन्तर इदानीम् अस्मद् हस्ते यः ताळपत्रग्रन्थः आगतः तत्र सपाठः न भवितुमर्हति इत्यादि कारणान्यपि तत्र सन्ति। परन्तु मूविङ्ग् एन्सैक्लोपीडिया शङ्करभगवत्पादः भाष्यलेखनसमये कियत् रेफरेन्सस् यच्छन्ति, कुतश्चित् रेफरेन्सस् यच्छन्ति। उपनिषद् महाभारत न केवलं विवेकानन्द, अस्माकं काले विवेकानन्दस्य समग्र साहित्यं पठन्तु। हाउ ही कोट्स फ्रॉम धर्मशास्त्र, ही कोट्स फ्रॉम उपनिषद्स, ही कोट्स फ्रॉम पुराणास, ही कोट्स वेयर फ्रॉम ही इज कोटिंग। He lived only for 40 years. Where from he is quoting? Memorization. सर्वं बुद्धौ स्थापनम् इति यः प्रकारः भारतीयाः जानन्ति स्म। तेन कारणेन एतत् सामर्थ्यम् आगतम्। इदानीम् अस्माकं शिक्षणपद्धतौ उपनेत्रम् आयाति। एषा पद्धतिरेव अस्माभिः इच्छापूर्वकं परित्यक्ता। वयं परतन्त्रा भवामः, अधिकाधिकं परतन्त्राः भवामः। गुणः उभयत्र वर्तते। तत्रैव गुणः, अत्र गुणो नास्ति इति नाहं कथयामि, भेदं दर्शयामि। अस्माकम् इदानीं शिक्षणपद्धतेः प्रकारः भिन्नः, तेषां शिक्षणपद्धतेः प्रकारः भिन्नः। सूत्रवाङ्मयं सर्वम् एतदर्थमेव आगतम्। यतः सूत्रं स्मृत्वा समग्रसूत्रार्थः न रटयितव्यः। सूत्रार्थं बुद्धौ स्थापयन्ति, सूत्रं तु जिह्वाग्रे स्थापयन्ति। सूत्रं जिह्वाग्रे स्थापयन्ति चेत् सूत्रार्थः बुद्धौ आयाति। समग्र ग्रन्थानां रटन बुद्धौ स्थापनापेक्षया तेषु दिवसेषु लैब्ररीस् नासन्, लेखन उपायाः नासन्, मुद्रणानि नासन्, तालपत्रग्रन्थाः नोपलभ्यन्ते। तेन कारणेन बुद्धौ स्थापयन्ति। बुद्धौ स्थापन प्रकारः कः? आद् गुणः सूत्रम् अक्षरत्रयमेव बुद्धौ वर्तते। परन्तु वृत्तिं पश्यति चेत् अवर्णादचिपरे गुणः एकादेशः स्यात्। पुनः तस्य उदाहरणानि। परन्तु इदं ट्यागिंग नाम बुद्धेः ट्यागिंग। इदानीं कंप्यूटर जनाः ट्यागिंग कुर्वन्ति खलु भवन्तः। इदमेव ट्यागिंग एव। सूत्राणि सर्वाणि ट्यागिंग टेक्निक् वर्तते। एतत् सूत्रं ट्याग् इव स्वीकृत्य बुद्धौ स्थापयतु। तत् ट्याग् द्वारा वन मोर विंडो विल ओपन फॉर यू।
तत्र समग्रं वर्तते अवर्णा दचिपरे एकादेश स्यात् गंगोदकं सर्वं दिस् इस् नथिंग बट टैगिंग इदानीं वयम् अवगच्छामः एतस्य माहात्म्यं यतः टैगिंग इदानीं जानीमः एतादृश प्रक्रियाभिः मेधसः वैलक्षण्यं मेधसः अत्युत्कट स्थितिं प्रापयितुम् एक ट्रेनिंग टेक्नोलॉजी आसीत् भारते अनफॉर्चुनेटली तद्वयं परित्यक्तवन्तः इदानीं परतन्त्रा भवितुम् इच्छामः भारते फ्री कंप्यूटर्स इच्छामः इति कथयन्ति इत्युक्ते पूर्वम् एट्लीस्ट् तत् टेबल्स् किञ्चित् कण्ठस्थी कुर्वाणाः आसन् इदानीं न कुर्वन्तु वयं एलिमेण्टरी स्कूल कृते आकाश इति वयं टैब्लेट्स् दद्मः इति कथयन्ति यच्छन्तु तेन किं भविष्यति 2 into 2 4 अपि सः बुद्ध्या कर्तुं न प्रभवति 2 into 2 कृत्वैव 4 अरैव् भविष्यति सा काचित् क्याल्कुलेटर् आवश्यकं पूर्वम् अणा इत्यादिकं यदा आसीत् मेजर्स् भिन्नविध मेजर्स् आसन् मेट्रिकल् नासीत् तदानीं ग्राम्यजनः यदा धान्यादिकं कृषिक्षेत्रे आयाति तस्य विक्रयण समये निमेषद्वये एतावत् धनं मया प्राप्तव्यमिति प्रत्येकः कृषिकः जानाति स्म अद्य स एव कृषीवलः तां शक्तिमेव न ददति अद्य क्याल्कुलेटर् नास्ति चेत् बिल् एव नागच्छति आपणतः यतः बुद्ध्या तत् गुणीकर्तुं शक्तिं नष्टवन्तः मेट्रिक् सिस्टम् अनन्तरमपि पूर्वं तु मेट्रिक् सिस्टम् अपि नासीत् पूर्वम् इतोपि काठिन्यम् आसीत् 16 annas some problems were there it involved so much of mathematical calculation to arrive at the plus and minus sa kutra smaha kutra agataha smrti nischay siddhartheshu naishnaye prasiddha sa इदानीं तरंग स्पृष्ट वस्तु दर्शनम् आहा मन्ये समयः इदानीं भोजन समयः जातः इदानीं भोजन समयः जातः पूर्वं श्लोकं पठतु तदनन्तरं विरमामः शतं विहाय भोक्तव्यमिति धर्मशास्त्रकाराः शतं विहाय भोक्तव्यम् उत्तरार्धं जानन्ति वा सहस्रं स्नानमाचरेत् शतं विहाय भोक्तव्यं सहस्रं विहाय स्नानमाचरेत् तत्र स्नानं नाम जलस्नानं न तत्र स्नानं नाम विद्याग्रहणं स्नातकः खलु स्नातो भवति खलु विद्याग्रहणानन्तरं सहस्रं विहाय स्नानमाचरेत् इत्युक्ते विद्याग्रहणं कर्तव्यम् अजलं स्नानम् अजलं स्नानम् अस्तु इदानीम् एतत् समम् वामाकाशप्रणिहितभुजं निर्दयाश्लेषहेतोः लब्धायास्ते कथमपि मया स्वप्नसन्दर्शनेषु पश्यन्तीनां न खलु बहुशो न स्थली देवतानां मुक्तास्थूलास्तरुभिशलयेष्वश्रुलेशाः पतन्ति अत्र स्थगयामः मध्याह्ने अस्माकं कक्ष्या 2:00 इति मन्ये यथा समयम् आगच्छामः किञ्चित् अग्रे नयामः धन्यवादः